श्री ललिता पंचरत्नम्। प्रातः स्मरामि ललितावदनारविन्दं बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलपालदेशम्। प्रातर्भजामि ललिताभुजकल्पवल्लीं रक्ताङ्गुलीयसदङ्गुलीपल्लवाढ्यम् माणिक्यहेमवलयां गदशोभवानां पुण्ड्रेक्षुचापकुसुमेषु सृणीर्दधानम्। प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्ठदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम्। प्रातः स्तुवे परशिवां ललितां भवानीं त्रयन्तवेद्यविभवां करुणानवाब्जम्। विश्वस्य सृष्टिविलयस्थितिहेतुभूतं विद्येश्वरीं निगमवाङ्मनसातिदूराम्। प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति। यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता घटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीललिता पञ्चरत्नम्।